इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। मुख्यवार्ताः। कृषिविधेयकत्रयाणां समर्थनं कुर्वन् उत्तराखण्डस्य कृषकाः कृषिमन्त्रीं मिलितवन्तः। श्वः प्रधानमन्त्री गुजरातप्रदेशं गत्वा विभिन्नानां विकासयोजनानां शिलान्यासं विधास्यति। अल्पसंख्यकमन्त्री श्री नकवी अकथयत् यत् भारते कोरोनाकाले लघुचलचित्राणि सूचनानां सञ्चारणे जागरूकताभिवर्धने च सशक्तां भूमिकां निर्वहन्ति। अपि च कोविड-19 महामार्याः स्वस्थतामितिः 98.4% अजातम्। कोरोनामहामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी श्वः कच्छ क्षेत्रस्य धोर्डोस्थानस्य यात्रां विधास्यति। प्रधानमन्त्री नैकेषां विकासकार्यक्रमाणां परियोजनानां च आधारशिलां संस्थापयिष्यति। एतासु परियोजनासु नवीकरणीयोर्जा उद्यानं, स्वचालितदुग्धसंयन्त्र प्रभृतयः परियोजनाः सन्ति। गुजरातप्रदेशः समुद्रीयजलस्य पानयोग्यजलरूपेण परिवर्तनक्रमे महान्ति कार्याणि करोति। चाबहार जलपोतस्थानविषयकं सम्मेलनं अद्य भविष्यति। अस्यां त्रिपक्षीयवार्तायां भारत, ईरान, उज्बेकिस्तान इति देशाः भागं ग्रहीष्यन्ति। अनया वार्तया व्यापारिणः, व्यापारसमुदायाश्च लाभान्विताः भविष्यन्ति। उज्बेकिस्तानदेशमतिरिच्य केन्द्रीय एशिया देशाः अपि अस्यां स्वरुचिं प्रदर्शितवन्तः। विदेशमन्त्रिणा निगदितं यत् भारतम् अन्यैः राष्ट्रैः साकं पारस्परिकं सुसम्बन्धं प्रदर्शयति। उत्तराखण्ड कृषिविधेयकम्। हरियाणा उत्तराखण्डयोः कृषकाणाम् एकैकं दलं ह्यः कृषिमन्त्रिणा नरेन्द्रसिंह तोमरेण सह मेलनम् अकरोत्। उभयोः राज्ययोः कृषकप्रतिनिधिभिः नूतनकृषिविधेयकस्य समर्थनं कृतम्। कृषिमन्त्रिणा कृषकेभ्यः आभारभारभरितभावपुरस्सरं धन्यवादो ज्ञापितः। अद्य अल्पसंख्यकप्रकरणमन्त्रिणा मुख्तार अब्बास नकवी इत्याख्येन उदीरितं यत् अस्माकं देशे लघुचलचित्राणि जनसामान्येषु जागरूकतावर्धनाय महत्वपूर्णां भूमिकां निर्वहन्ति। जायमानायाः कोरोनामहामार्याः विरुद्धे युद्धे सर्वजनजागरणाय लघुचलचित्रैः भूयोऽपि जागरूकता वर्धिता। अनेन एतदुक्तं यत् नवदिल्ल्यां समायोजिते अन्ताराष्ट्रिय कोरोना वायरस शॉर्ट फिल्म फेस्टिवल इत्याख्ये सम्मेलने अस्मिन् सम्मेलने अष्टोत्तरशत देशानां 28 लघुचलचित्राणि प्रदर्शितानि। अत्रावसरे सर्वकारः, समाजः, लघुचलचित्राणि, सञ्चारमाध्यमाः राष्ट्रहिताय पूर्णतः निष्ठाभावेन स्वोत्तरदायित्वं जानन्ति इत्यपि अमुना संसूचितम्। देशे कोरोनामहामार्याः स्वस्थतामानं प्रायशः 95% विवर्धितम्। विगत 24 होरासु 75,630 जनाः कोरोनामहामारीतः स्वस्थीभूय गृहं प्रत्यागताः। तत्रैव 1,70,27,000 जनाः संक्रमणग्रस्ताः अंकिताः। अद्यावधि आहत्य संक्रमणग्रस्तानां जनानां संख्या 84,098,00,000मिता अधिगता। स्वास्थ्यमन्त्रालयानुसारं विगते अहोरात्रे विषाणुदुष्प्रभाविताः 36,000 जनाः कालकवलिताः अभूवन्। इत्थं दिवं प्रयातानां संख्या समेध्य 43,100,000 यावत् जाता। भारतीय आयुर्विज्ञान अनुसन्धान परिषदा संसूचितं यत् विगतदिने 8,50,000तोप्यधिकानां जनानां कोरोना प्रारूप परीक्षणं विहितम्। सूचना प्रसारण मन्त्रिणा प्रकाश जावडेकर महोदयेन प्रोक्तं यत् देशः कोरोना महामारी विरुद्धे युद्धे सुदृढ़ स्थितौ वर्तते।
अत्रावसरे एतदपि उक्तं यत् प्रधानमन्त्री कोरोना महामार्या स्थितिविषये जनवरी मासे एव जानाति स्म। अत एव एतस्याः नियन्त्रणे सामान्यीकरणे च आवर्षं सोत्साहं कार्यं समाचरितम्। इत्थं स्वकीये वक्तव्ये भूयोऽपि प्रधानमन्त्री प्रशंसितः। भवन्तः इयं वार्ता आकाशवाणीतः आकर्णयन्तः सन्ति। रक्षामन्त्री राजनाथसिंहः कोविड-19 प्रसंगे उक्तवान् यत् सर्वकारेण महामारीतः प्रभाविरीत्या निरोधार्थं भविष्यत्कालिकाः पदक्षेपाः विहिताः सन्ति। अस्यां भीषणसंकटस्थितौ जनेभ्यः वित्तीयसहायता खाद्यसुरक्षाश्च सर्वकारेण प्रदत्ता। फिक्की एन्युअल कॉन्क्लेव इत्याख्यस्य सत्रं सम्बोधयता अमुना आत्मनिर्भर भारत पुटके उद्घोषितं 20 लक्षकोटिमितधनद्वारा निर्धनेभ्यः, श्रमिकेभ्यः, लघु उद्यमशीलेभ्यश्च विशेषसहायतायाः उल्लेखः कृतः। वित्तमन्त्री निर्मला सीतारमणवर्या आगामी सत्रस्य बजटाख्ये प्रास्ताविके वित्तीय आयव्यय प्रपत्रसन्दर्भे अद्य मूर्धन्येभ्यः उद्यमिभ्यः आभासीय विचारविमर्शः कुर्वती अस्ति। उपवेशनेऽस्मिन् वित्तसचिवः डॉ ए.बी. पाण्डेयः, आर्थिककार्यविभागस्य सचिवः तरुणबजाजः, मुख्यार्थिकपरामर्शदः के.वी. सुब्रह्मण्यमादिभिः सह अनेके अधिकारिणश्चापि सन्ति। अस्मत् वार्ताहरः सूचितवान् यत् विगतेभ्यः नैकवर्षेभ्यः वित्तमन्त्रालयः वार्षिक आयव्ययसंकल्पनापत्रस्य संसदि उपस्थानात् प्राक् एतादृशोपवेशनस्य परम्परा निर्वहति इति। अद्य राष्ट्रे नीति आयोगेन दृष्टिकोण 35-द्विसहस्रतमस्य श्वेतपत्रस्य प्रकाशनं कृतम्, यस्मिन् जनसामान्यस्य स्वास्थ्यनिरीक्षणात्मिकी व्यवस्था कथं सुनिश्चितं भवेदिति निर्दिष्टम्। श्वेतपत्रमिदं आयुष्मान् भारताख्ये स्वास्थ्यकार्यक्रमे त्रिस्तरीयायाः सार्वजनिक स्वास्थ्यप्रणाल्याः एकीकरणद्वारा सार्वजनिक स्वास्थ्यनिरीक्षणं कथं भवेदिति निर्दिशति। पत्रमिदं विस्तारित प्रयोगशालादीनाम् आवश्यकतां क्षमताञ्चापि रेखांकयति। विषयेऽस्मिन् स्पष्टीकृतं यत् केन्द्र राज्य मण्डलादीनाम् अन्योन्याश्रिता एषा संघीय प्रणाली अस्ति। श्वेतपत्रस्यास्य प्रकाशनावसरे नीति आयोगस्य उपाध्यक्षः डॉ राजीव कुमारः, स्वास्थ्यमन्त्रालयस्य प्रतिनिधिभूतः डॉ विनोद के पालः, मुख्यप्रबन्धकः अमिताभ कान्तश्च आसन्। तैः एव सम्पादितं प्रकाशितं च। यूनाइटेड किंगडम इति देशस्य विदेशसचिवः डोमिनिक रैब 4 दिवसीय भारतयात्रायां विद्यते। असौ स्वयात्रायां भारत यूनाइटेड किंगडम देशयोः परस्परहितसम्बद्धान् द्विपक्षीयां, क्षेत्रीयां, अन्ताराष्ट्रिय प्रकरणानां च वार्तां श्वो नवदिल्ल्यां विदेशमन्त्रिणा डॉ सुब्रह्मण्यम जयशंकरेण सह चर्चां विधास्यति। सहैव पर्यावरणमन्त्रिणा जावडेकरवर्येण, शिक्षामन्त्रिणा डॉ रमेश पोखरियालवर्येण च आधिकारिक उपवेशनं करिष्यति। वरिष्ठो भाजपा नेता, केन्द्रीय सूचना प्रसारण मन्त्री च प्रकाश जावडेकरः प्रत्यपादयत् यत् अचिरमेव विभिन्नेष् राज्येष् समधिगताः निर्वाचनपरिणामाः संसूचयन्ति यत् प्रधानमन्त्रिणो नरेन्द्रमोदिनो नेतृत्वे अपि तस्य जनकल्याणनीतिष् जनसामान्यं विश्वसिति इति। नवदिल्ल्यां वार्ताहरसम्मेलनं सम्बोधयता श्रीप्रकाश जावडेकरेण प्रत्यपादितं यत् भारतीय जनता पार्टी इति दलेन बोडोलैंड क्षेत्रीय परिषदः निर्वाचने अतीव उत्कृष्ट प्रदर्शनं व्यदधात्। तेन प्रोक्तं यत् दलेन बोडोलैंड क्षेत्रीय निर्वाचनाय मुख्य कार्यकारी सदस्यत्वेन उद्घोषितः। सहैव गोवा प्रान्तेऽपि मण्डलस्तरीय निर्वाचनेष् भाजपादलस्य स्थितिः समीचीना अस्ति इति वार्ताः। इयं वार्ता प्रसारणम् आकाशवाणीतः प्रस्तूयते।